श्रीमात्रे नमः। ओम श्री गुरुभ्यो नमः। श्री मूक पंचशती आर्याशतकं 51 to 60 श्लोकास्। अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालतासपर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्बामि मनसि किञ्चन कम्पातडरोहि सिद्धभैषज्यम् अणुमितकुचकाठिन्याम् अधिपक्षः पीडम् अङ्गजन्मरिपोः आनन्दतां भजेताम् आनङ्गब्रह्म तत्त्वबोधशिराम् ऐक्षिषि पाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनयाम् आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिम् आद्रिये विद्याम् मूकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चनकाञ्जीविहारदौरेयम् पञ्चशरीयं शम्भोः वञ्जनवैदग्ध्यमूलम् अवलम्बे परिणतवतीं चतुर्धा पदवीं सुधियां समेत्य सौषूम्नीं 50 अर्णकल्पितपदशिल्पां त्वां नमामि कामाक्षी आदिक्षन् मम गुरुराट् आदिक्षान्त अक्षरात्मिकां विद्याम् स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगताम्। श्रीमात्रे नमः।